श्रीगुरुभ्यो नमः। वैयाकरणभूषणसारः स्फोटनिर्णयः दर्पणव्याख्या। इदानीम् उपाधिविषये विचारः कृतः। तत्र वर्णेषु अनेके वर्णाः सन्ति। तत्र तावत् एकत्वं मिलित्वा सर्वेषु अपि वर्णेषु एकपदत्वम् इति ज्ञानं स्यात्। सर्वेषु अपि वर्णेषु एकं पदम् इति ज्ञानं स्यात्, अथवा एकं वाक्यम् इति ज्ञानं स्यात्। तत् कथं भवति? वस्तुतः वर्णेषु नानात्वमेव विद्यते, एकत्वं नास्ति। यदि एकत्वं नास्ति तर्हि एकत्वप्रतीतिः कथं भवति इति पृष्टे उपाधिम् आदाय अत्र एकत्वज्ञानं भवति इति उक्तम्। उपाधिः कः इत्युक्ते तद् बहु उक्तम्। तत्र एकस्मृतिरूपधीविषयत्वस्य उपाधेः सत्त्वेन एकत्वम् इति अन्ते उक्तम्। अनुभवे यद्यपि गकारः, औकारः, विसर्गः इति त्रयः वर्णाः अनुभवे पृथक् पृथगेव विषयी भवन्ति, अतः तत्र त्रिषु अनुभवरीत्या त्रिषु एकत्वं नास्ति, भिन्नत्वं विद्यते। तथापि स्मृतिः कालान्तरे यदा स्मर्यते तदानीं तादृशस्मृतौ एतेषां त्रयाणां यदा विषयत्वं तदानीमपि एते त्रयः भिन्नभिन्नाः एव। तथापि एकस्मृतिविषयत्वं विद्यते इति कारणात् स्मृतिगत एकत्वम् आदाय एतेषु एकत्वम् इत्युक्ते एकपदत्वम्, एकं पदम् इति ज्ञानं तत् सम्भवति इति उक्तम्। तदानीं तस्य प्रत्युत्तरं खण्डनं कथं कृतम् इत्युक्ते स्मृत्यारूढत्वम् आधारीकृत्य यदि स्मृतिनिष्ठ एकत्वं तावत् तद्विषयेषु आरोप्यते, आरोप्य व्यवहारः यदि सङ्गच्छते साधुः, तर्हि शशकुशपलाशाः इत्यत्र एकस्मृतिविषयत्वं शशस्य, कुशस्य, पलाशस्य च विद्यते इति कारणात् तत्र शशकुशपलाशेषु एकत्वमेव स्यात्। यदि एकत्वं तर्हि शशकुशपलाशाः इति बहुवचनं न स्यात्, परन्तु बहुवचनम् असाधु, एकत्वमेव साधु इति स्यात्। परन्तु लोकव्यवहारे एकत्वम् असाधु, बहुवचनं तावत् साधुः। तर्हि स्मृतिविषयत्वात् स्मृतिनिष्ठ एकत्वमादाय तद्विषयेषु एकत्वम् इति पक्षः न उचितः इति तावत्पर्यन्तं पाठितम्। तदनन्तरं नाप्येकार्थबोधकारणत्वस्य उपाधित्वं प्रतिवर्णं बोधादर्शनेन वर्णेषु बोधहेतुत्वस्य अभावात्। इदानीं वदति गकारः पृथक् वर्णः, औकारः पृथक्, विसर्गः पृथक्, भिन्नः। तथापि इदानीं तावत् स्मृतेः उपाधित्वं नास्ति इति खण्डितं। तर्हि अन्यः कश्चन उपायः। कः उपायः इत्युक्ते एतेषां त्रयाणाम् इत्युक्ते गकार, औकार, विसर्गाणां कश्चन स्वभावः समानः विद्यते। कः इत्युक्ते स्वभावः इत्युक्ते धर्मः। एकार्थबोधं प्रति कारणत्वं येषु त्रिषु अस्ति। गौः इत्युक्ते पशुविषयकबोधः भवति। पशुः तावत् एकः एव पशुः। एवञ्च यद्यपि अनेके पशवः तथापि तेषां तावत् एकार्थत्वेन ग्रहणं। तर्हि एक इत्युक्ते पशुभिन्नपदार्थः नास्ति इत्यर्थः। एका पशुत्वजात्यवच्छिन्नत्वेन एकः पदार्थः इति। तर्हि एकार्थबोधकत्वम् एक इत्युक्ते समान इति स्वीकुरु। समानपदार्थबोधकत्वं येषु विद्यते तेषु वर्णेषु एकत्वं।
एते सर्वेपि एते सर्वेपि समानाः एव। कथम्? एतैः सर्वैः अपि एकः एव पदार्थः बोध्यते। एतैः सर्वैः अपि वर्णैः पृथक् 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 पदार्थाः न बोध्यन्ते। गकारेण अन्यः अर्थः, औकारेण अन्यः अर्थः इति न अस्ति। एवञ्च समानार्थबोधकत्वं येषु विद्यते तस्मिन् समाने अर्थे यत् एकत्वं विद्यते तादृश एकत्वम् आदाय एतेषु वर्णेषु तावत् एकं पदम् इत्येवं रीत्या व्यवहारः संगच्छते इति सः वदति। एकार्थबोधकारणत्वस्य उपाधित्वम् एकार्थबोधकारणत्वं कुत्र विद्यते? एतेषु त्रिषु विद्यते। अतः एक अर्थबोधकारणानि सन्ति एते वर्णाः। कारणत्वम् एतेषु अस्ति इति कारणात् एवञ्च एतत् तृतीयबोध्य अर्थे एकत्वं विद्यते इति कारणात् तादृश एकत्वम् आदाय अथवा इदानीं तथैव भवतु एकत्वम् आदाय एतेषु एकं पदम् इति व्यवहारः संगच्छते तदेव उपाधिः इति वक्तुं शक्यते इति सः वदति। एकार्थबोधकारणत्वस्य उपाधित्वं न तदपि न संगच्छते। किं कारणं? पश्यतु, इदानीं कः विचारः आरब्धः इत्युक्ते एतेषां त्रयाणाम् एते त्रयः वर्णाः पृथक् पृथक् यदि अर्थं बोधयन्ति तर्हि प्रथमः वर्णः पर्याप्तः, द्वितीयतृतीयवर्णयोः आवश्यकता नास्ति इत्येवम् आरब्धं किल। तर्हि ग इत्यस्य पशुरूपार्थबोधकत्वं नास्ति इत्येव अङ्गीकर्तव्यम्। अस्ति इति यदि अङ्गीक्रियते तर्हि औकारः व्यर्थः, एवमेव विसर्गः व्यर्थः। एवमेव औकारः यदि वाचकः तर्हि गकारः व्यर्थः, एवं स्यात्। एतत् सर्वं पूर्वमेव दृष्टं। तर्हि एतेषु त्रिषु अपि एकार्थबोधकत्वं नास्ति। प्रथमं तावत् एकार्थबोधकत्वं नास्ति। इदानीं का प्रक्रिया इत्युक्ते गौः इति त्रयः वर्णाः पृथक् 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 उच्चार्यन्ते। तत्र अन्तिमस्य विसर्गस्य उच्चारण अनन्तरम् अर्थबोधः भवति। अर्थबोधं प्रति कारणत्वं कस्य इत्येव इदानीं विचारः। त्रयः वर्णाः उच्चारिताः, तदनन्तरं तावत् अर्थबोधः जातः। अर्थबोधापेक्षया अव्यवहितपूर्ववर्ती कः इत्युक्ते केवलं विसर्गः एव। तर्हि केवलं विसर्गस्य यदि कारणत्वं तर्हि इतरयोः औकारगकारयोः वैयर्थ्यं स्यात्। अतः कारणत्वं कुत्र कल्पनीयम् इत्येव चर्चा आरब्धा। यदि एतत् त्रितयं मिलित्वा एकं पदम् इति अङ्गीक्रियते इति यदि अङ्गीकुर्मः तर्हि किं भवति? अर्थबोधरूपकारणस्य उत्पत्तेः प्राक् यत् पदं विद्यते तदेव पदं कारणम् इति वक्तुं शक्नुमः। इदानीं पुनः वक्तव्यं वा? गकार औकार विसर्ग, गकारः उच्चारितः श्रुतः, औकारः उच्चारितः श्रुतः, विसर्गः अपि उच्चारितः श्रुतः। तदनन्तरं तावत् पशुविषयकज्ञानं भवति। पशुविषयकज्ञानरूपं कार्यं प्रति कारणं किम् इति अस्माकं संशयः। ततः पूर्वं किं विद्यते? विसर्गः विद्यते। केवलं विसर्गः एव कारणम् इति यदि अङ्गीकुर्मः तर्हि इतरयोः वैयर्थ्यं स्यात्। मिलित्वा तत् एतेषां त्रयाणां कारणत्वम् इत्युक्ते मेलनं न भवति क्षणिकत्वात्। तर्हि किं केनापि प्रकारेण एतेषु त्रिषु एकत्वं विद्यते इति अस्माभिः अङ्गीकर्तव्यं। तथा अङ्गीकृते सति यद्यपि त्रयः भिन्नभिन्नाः तथापि पदत्वमादाय एकपद अवयवीभूतत्वम् इति अयं धर्मः त्रिष्वपि विद्यते। एकपदघटकत्वम् एतेषु विद्यते, एकपद अवयवत्वम् एतेषु विद्यते।
इति तत् किञ्चित् आदाय एतेषु त्रिषु अपि एकत्वं सम्पादयितुं शक्नुमः। यदि एकत्वं सम्पाद्यते तर्हि पशुविषयकबोधोत्पत्तेः प्राक् एकत्वविशिष्टत्वेन यः पदार्थः विद्यते स एव यः शब्दः यः ध्वनिः विद्यते स एव कारणम् इति वक्तुं शक्नुमः। तर्हि एकत्वं तावत् किम् आदाय एकत्वं भवति इत्युक्ते उपाधिकृतम् एकत्वम् इति त्वया आरब्धम्। उपाधिः कः इत्युक्ते कः इति पृष्टे तद्भवतु एतद्भवतु इति बहु उक्तम्। इदानीं किम् उच्यते? समान अर्थबोधकत्वं येषु वर्णेषु विद्यते ते सर्वेपि ध्वनयः शब्दाः एकं पदम् इति व्यवहारयोग्याः इति उक्तं किल। तर्हि त्वया कीदृश अभिमानं विद्यते इति पृष्टे पशुरूपपदार्थबोधकत्वं एतेषु त्रिषु अपि अस्ति इति झटिति प्रौढ्या त्वया उक्तं। तत्रैव विचारः वस्तुतः ग इत्यत्र इदानीं तव रीत्या किं वक्तव्यं? ग इत्यस्यापि पशुरूपपदार्थबोधकत्वम् अस्ति, औ इत्यस्यापि पशुरूपपदार्थबोधकत्वम् अस्ति, विसर्गे अपि पशुरूपपदार्थबोधकत्वम् अस्ति। एवं च त्रिष्वपि समान अर्थबोधकत्वम् अस्ति इति कारणात् त्रिष्वपि एकपदत्वम् अस्ति, एकपदघटकत्वम् अस्ति इति वक्तव्यम् इति त्वया उच्यते। पूर्वं तावत् पशुरूपपदार्थबोधकत्वं गकारे नास्ति एव किल, तत्र एव किल विप्रतिपत्तिः आगता। पशुरूपपदार्थबोधकत्वं गकारस्य विद्यते वा न वा संशयः। गकारस्य विद्यते इति अङ्गीकारे इतरयोः वैयर्थ्यं, विसर्गे विद्यते इति अङ्गीकारे इतरयोः वैयर्थ्यम्। एवञ्च एकार्थबोधकत्वं त्रिषु अपि एकार्थबोधकत्वं न अर्थबोधकत्वमेव नास्ति इति कारणादेव कथं वा एतेषां सार्थक्यं साधनीयम् इति किल विचारः। अस्मिन् क्षणे अस्मिन् सन्दर्भे एकार्थबोधकत्वे सति एकपदघटकत्वम्, एकपदघटकत्वे सति एकार्थबोधकत्वम् इति अन्योन्याश्रयः आगच्छति। एवञ्च युक्तिः न शोभना युक्तिः न इति वदति। नापि एकार्थबोधकारणत्वस्य उपाधित्वं प्रतिवर्णं बोध अदर्शनेन वर्णेषु बोधहेतुत्वस्य अभावात् नास्ति। तर्हि बोधहेतुत्वे सिद्धे एव प्रथमं बोधहेतुत्वं सिद्धं स्यात्, तदनन्तरम् एकार्थविषयकबोधहेतुत्वं स्यात्। येषु येषु वर्णेषु एकार्थबोधहेतुत्वं विद्यते तेषां तावत् एकपदत्वम् इति अङ्गीकर्तव्यं, तदेव न सिद्धं किल। अतः तदनन्तरं न च चर्मवर्णानुभवानन्तरं दृष्टबोधान्यथानुपपत्त्या उक्तसाहित्यकल्पनया समूहे च बोधहेतुत्वस्य सत्वात् तादृश उपाधिकृतम् एकत्वं वर्णेषु सुलभम् इति वाच्यं। तदनन्तरम् अन्यद् वदति। इदानीं कश्चन व्यवहारः विद्यते। समूहे यः धर्मः विद्यते सः धर्मः अवयवेषु अपि विद्यते इति कुत्रचित् अस्माभिः अङ्गीक्रियते। इदानीं तावत् तत्र इदानीं 10 जनाः आगच्छन्ति। एते सर्वेपि के इति प्रश्नः। एते सर्वेपि चेन्नैवासिनः इति वदति। तर्हि 10 मनुष्यान् उद्दिश्य चेन्नैवासिनः इति निर्दिष्टम्। तर्हि 10 मनुष्याः चेन्नैवासिनः इत्युक्ते तत्र एकैकः अपि मनुष्यः चेन्नैवासी एव। एवञ्च समुदायं प्रति चेन्नैवासिनः इति यः निर्देशः सः निर्देशः एकैकस्मिन्नपि अन्वेति। एवञ्च समुदाये यः व्यवहारः सः अवयवेपि पर्यवस्यति। सः व्यवहारः सः धर्मः तत्र पर्यवस्यति। तद्वत् अयं वदति ननु एवम् अन्यथा अहं पुनः वदामि। कथम् इत्युक्ते ग औ ह गौः इति उच्यते। गौः इति विसर्ग
गौः इति विसर्ग उच्चारण अनन्तरं बोधः भवति। विसर्ग उच्चारण अनन्तरमेव बोधः भवति, विसर्ग उच्चारणात् पूर्वं बोधः न भवति इति कारणात् बोधं प्रति कारणत्वं विसर्गे अङ्गीकर्तव्यम् अथवा एतेषु त्रिषु अङ्गीकर्तव्यं कारणत्वं। त्रयः तावत् नैव युगपत् त्रयः नैव तिष्ठन्ति इति कारणात् त्रिषु कारणत्वकल्पनं न घटते। यद्यपि न घटते वस्तुतः, तथापि अस्माभिः कश्चन समूहः कल्प्यते। किं कथम् इत्युक्ते, यदि कार्यं विद्यते तर्हि पूर्वत्र यः विद्यते स एव कारणं भवितुमर्हति। सः यदि तस्य स्वरूपतः कारणत्वं यदि न घटते तर्हि तत्र कारणत्वम् अस्माभिः कल्प्यते। इदानीं किं तत्र चतुर्थक्षणे पशुविषयकबोधः जातः, पशुविषयकबोधरूपं कार्यं जातं। यदि कार्यं जातं ततः पूर्ववर्ती यः स एव कारणं भवितुमर्हति, तर्हि कारणं कः? विसर्गः इत्युक्ते केवलविसर्गस्य कारणत्वं तावत् न सिद्ध्यति। यदि तथा अङ्गीक्रियते इतरयोः वैयर्थ्यं, तर्हि इतरयोः अपि कारणत्वं इतरयोः अपि कारणत्वं स्यात्। तर्हि त्रयाणां मिलित्वा कारणत्वं भवतु इत्युक्ते त्रयाणामपि मेलनं न भवति। एवञ्च मेलनं न भवति इति कारणात् समूहः वस्तुतः न भवति। यद्यपि वस्तुतः न भवति तथापि कोऽपि कारणत्वेन कल्पनीयः इति कृत्वा अविद्यमानः कश्चन समूहः विद्यमानत्वेन कल्प्यते। तस्मिंश्च कल्पिते समूहे कारणत्वम् अस्माभिः अङ्गीक्रियते। तथा अङ्गीकर्तव्यमेव विद्यते, न अन्यः मार्गः विद्यते। एवं तैः अन्यः मार्गः। इदानीं पश्यतु, समूहः कश्चन कल्प्यते किल, तादृशसमूहेन एव तादृशः समूहः एव तत्र बोधं प्रति कारणं भवति। यदि समूहः बोधं प्रति कारणं, तर्हि समूहे ये अवयवाः सन्ति ते अपि बोधं प्रति कारणीभूताः एव। इदानीमेव अवयविनी यः धर्मः सः अवयवे पर्यवस्यति इत्युक्तम्। एवञ्च समूहे तावत् कीदृशं बोधकारणत्वं स्यात्। एवञ्च एकार्थबोधकारणत्वं एतेषु त्रिष्वपि विद्यते इति कारणात् एकार्थबोधकारणत्वं येषु विद्यते तेषाम् एकपदत्वम् इति एवम् अङ्गीकुर्मः इति सः वदति। पुनः पश्यतु, तत्र चरमवर्णानुभवानन्तरं दृष्टबोधान्यथानुपपत्या यः बोधः दृष्टः अन्यथानुपपत्या सः बोधः तावत् इतः परं यः उपायः अङ्गीक्रियते तम् उपायं यदि त्यजामः अन्यथा अन्येन मार्गेण अनुपपत्या तावत् तत्र बोधः न उपपद्यते इति कारणात्, अवगतं वा? दृष्टबोधान्यथानुपपत्या उक्तसाहित्यकल्पनया साहित्यं तावत् समूहत्वम् अस्माभिः कल्प्यते। समूहे च बोधहेतुत्वस्य सत्वात् इदानीं कल्पिते समूहे बोधहेतुत्वम् अस्ति, बोधकारणत्वम् अस्ति सत्वात् तादृश उपाधिकृतम् एकत्वं। तादृश उपाधिः इत्युक्ते समूहरूप उपाधिकृतम् एकत्वं। समूहः कः? एकः समूहः। एवञ्च समूहरूप तादृश उपाधिकृतम् एकत्वं कुत्र विद्यते? वर्णेषु विद्यते इति सुलभम् इति सः वदति। न च वाच्यं बोधहेतुत्वे सहि साहित्यकल्पनं, साहित्ये सति बोधहेतुत्वसिद्धिः इति अन्योन्याश्रयस्य दुष्परिहरणीयत्वात्। पश्यतु, इदानीं साहित्यं कल्पनीयं। कुत्र साहित्यं कल्प्यते? तावत् गकार औकार विसर्गेषु मया साहित्यं कल्प्यते, समूहत्वं कल्प्यते इति यदि कश्चन वदेत् तर्हि तं प्रति किं वयं पृच्छामः? किमर्थं गकार औकार विसर्गेषु साहित्यं कल्प्यते?
गौः चरति इत्यत्र चकारेण साकं साहित्यं कल्प्यताम् इत्युक्ते गौः चरति इति वदति तदानीं न केवलं गकार औकार विसर्गेषु अपि तु चकारे अपि इत्युक्ते गकार औकार विसर्ग चकारेषु समूहत्वं कल्प्यताम् चरति इत्यत्र गकार औकार विसर्ग चकार अकारेषु समूहत्वं कल्प्यताम् अथवा गकार औकार विसर्ग चकार अकार रेफेषु समूह कल्पयति वा त्वं न तर्हि तत्र किं वदसि येषां वर्णानाम् एकार्थबोधकत्वं विद्यते तेषामेव वर्णानां तेषु एव वर्णेषु समूहत्वं कल्प्यते तर्हि एकार्थबोधकत्वम् इति धर्मम् अपेक्ष्य एव समूहत्वं समूहत्वे सिद्धे एव एकार्थबोधकत्वम् इति एवं पुनः अन्योन्याश्रयः आगच्छति किल एकार्थबोधकारणत्वम् इदानीं एकार्थबोधकत्वम् इत्युक्ते कारणत्वं बोधकारणत्वं बोधकत्वं समानमेव किल चरमवर्णानुभवानन्तरं दृष्टबोधान्यथानुपपत्या उक्तसाहित्यकल्पनया समूहे बोधहेतुत्वस्य पश्यतु दृष्टबोधः सः किं वदति चरमवर्ण अनुभवानन्तरं बोधः दृष्टः इत्युक्ते बोधः जातः यदि कस्मात् जातः बोधः एकस्मात् समूहात् एकः समूहः न सिद्धः किल येषां तावत् एकबोधहेतुत्वं विद्यते तेषां समूहः तर्हि पुनः बोधमादाय एतेषु त्रिषु बोधहेतुत्वं विद्यते इति वदसि बोधहेतुत्वं त्रिषु न सम्भवति इति पृष्टे समूहत्वं कल्प्यते तदपेक्षते एवञ्च बोधहेतुत्वं येषु वर्णेषु विद्यते तस्मिन् ज्ञाते एव समूहत्वकल्पनं समूहत्वे सिद्धे एव तस्य समूहस्य एकार्थबोधकत्वम् इति पुनः இன்னொரு சொல்லி பாருங்க चरमवर्णानुभवानन्तरं दृष्टबोधान्यथानुपपत्या उक्तसाहित्यकल्पनया समूहे च बोधहेतुत्वसत्वात् तादृश उपाधिकृतम् एकत्वं वर्णेषु सुलभम् इति न च वाच्यं बोधहेतुत्वे सति साहित्यकल्पनं साहित्ये सति बोधहेतुत्वसिद्धिः इति अन्योन्याश्रयः दुष्परिहरणीयत्वात् तस्मात् तर्हि किम् इदानीं तव या समस्या विद्यते सा समस्या ममापि विद्यते अहमपि एते एव वर्णाः एतेषां स्वतः एतेषु वर्णेषु स्वतः अर्थबोधहेतुत्वम् अस्ति इति नाहमपि अङ्गीकर्तुं शक्नोमि ममापि तादृश आशा विद्यते एवञ्च त्रिषु तावत् एकार्थबोधहेतुत्वं कल्पयितुं नाहमपि प्रभवामि परन्तु त्वया उपाधिमादाय उपाधिकृतम् एकत्वम् अवयवेषु आरोप्यते इति सः मार्गः समीचीनः नास्ति दोषः विद्यते अतः किम् अन्यः कश्चन उपायः स्वीकर्तव्यः कः सः इति पृष्टे अनुपाधिकः अबाधितश्च कश्चन स्वीकर्तव्यः एवञ्च उपाधिः इति एकः न स्वीकर्तव्यः उपाधिम् आदाय उपाधिकृतम् एकत्वम् आदाय एतेषु एकत्वम् इति तावत् उपाधिमादाय उपायः न कर्तव्यः अनुपाधिकः अबाधितश्च त्वया यदि एतादृशम् अङ्गीक्रियते तर्हि बाधः भवति परस्परम् अबाधितश्च पदवाक्यैकत्वप्रत्ययः यः प्रत्ययः एवञ्च किं ज्ञानं तत् पदैकत्वप्रत्ययः वाक्यैकत्वप्रत्ययः एकं पदम् इति किञ्चित् ज्ञानम् एकं वाक्यम् इति किञ्चित् ज्ञानं स्यात् तच्च ज्ञानं कथं स्यात् उपाधिमादाय तादृश ज्ञानं न स्यात् इदानीं त्वया उक्त प्रकारेषु सर्वेपि प्रकाराः उपाधिमादाय एव एकपदत्वज्ञानं भवति उपाधिम् आदाय एव उपाधिं स्वीकृत्य एव
एकवाक्यत्वज्ञानं भवति इति एवम् उक्तं किल तन्मास्तु तत्र तावत् दोषाः सन्ति एवञ्च एकपदत्वप्रत्ययः एकवाक्यत्वप्रत्ययश्च कीदृशः स्यात् इति पृष्टे अनुपाधिकः स्यात् उपाधिमादाय न कृतः स्यात् अबाधितश्च स्यात् कुत्रापि तस्य बाधः न स्यात् तादृशः उपायः कः इति पृष्टे तस्मात् अनुपाधिकः अबाधितश्च पदवाक्यैकत्वप्रत्ययः वर्णातिरिक्तवाचकमन्तरा न सम्भवति इत्युक्ते इदानीम् अस्माभिः किम् अङ्गीकर्तव्यम् एते वर्णाः एव वाचकाः इदानीं त्वया इत्युक्ते युष्माभिः सर्वैः अपि मीमांसकाः वा नैयायिकाः वा वैशेषिकाः वा एते सर्वेपि किं कुर्वन्ति इत्युक्ते तत्र वर्णमेव वाचकत्वेन अङ्गीकृत्य एते विचारं कुर्वन्ति बोधकारणत्वं कुत्र विद्यते बोधकारणत्वं कुत्र सम्भवति वर्णेषु एव सम्भवति परन्तु एते वर्णाः तावत् मिलित्वा अवस्थातुं न शक्नुवन्ति तर्हि कथम् उपाधिमादाय वदामः वा इति किमपि विचार्यते एवञ्च वर्णान् त्यजतु वर्णान् त्यक्त्वा अन्यस्य कस्यचित् वाचकत्वं विद्यते इति अङ्गीकृत्य यदि विचारं कुर्मः तर्हि साधु भवति इति वदति किमिति वर्ण अतिरिक्तवाचकम् अन्तरा वर्ण अतिरिक्तत्वेन कश्चन वाचकत्वेन स्वीकर्तव्यः यदि न स्वीक्रियते तदानीं तावत् एतत् न सिद्ध्यति वाचकत्वम् अन्तरा न सम्भवति किं न सम्भवति इत्युक्ते पदैकत्वप्रत्ययः एतेषु गकार औकार विसर्गेषु एकं पदम् इति ज्ञानम् एकं वाक्यम् इति ज्ञानं उपाधिम् आदाय न वक्तुं शक्यते तच्च ज्ञानं यदि अबाधितं स्यात् तर्हि गकारः वाचकः औकारः वाचकः विसर्गः वाचकः इति विद्यते किल एतत् सर्वं तत्त्वा एतत् तृतीयं त्यक्त्वा एतद् अतिरिक्ततया अन्यः कश्चन वाचकः इति यावत्पर्यन्तं न स्वीक्रियते तावत्पर्यन्तं परिहारः नास्ति वाचकत्वं वाचकम् अन्तरा न सम्भवति इति कारणात् तादृशप्रत्ययविषयः कश्चन स्वीकर्तव्यः तादृशप्रत्ययविषयः इत्युक्ते किम् इत्युक्ते पदैकत्वप्रत्ययः इत्युक्ते एकं पदम् इति ज्ञानम् एकं वाक्यम् इति ज्ञानं तस्य ज्ञानस्य च विषयः कः एते वर्णाः इति त्वया आग्रहेण किं विचार्यते एतान् वर्णान् त्यजतु वर्णातिरिक्तः कश्चन विद्यते इति स्वीकुरु स एव वर्णातिरिक्तः वाचकः इति स्वीकुरु ध्वनिभ्यः अतिरिक्तः यः स एव वाचकः इति यदि स्वीक्रियते तस्मिन् किं सम्भवति समानपदत्वं सम्भवति तत्र तावत् एकपदत्वं सम्भवति स च कः स एव स्फोटः तद्वदति न सम्भवति इति तादृशप्रत्ययविषयः स्वीकर्तव्यः तादृशप्रत्ययः नाम पदैकत्वप्रत्ययविषयः पदैकत्वप्रत्ययविषयः कः वर्णाः न वाक्यैकत्वप्रत्ययविषयः कः वर्णाः न अपि तु पदैकत्वप्रत्ययविषयः पदस्फोटः वाक्यैकत्वप्रत्ययविषयः वाक्यस्फोटः क्लेशः नास्ति तदनन्तरं सः पृच्छति ननु तव मतेपि प्रत्येकवर्णाभिव्यक्तस्फोटेन अर्थबोधादर्शनात् वर्णसमुदायाभिव्यक्तस्फोटस्यैव वाचकता वाच्या इति समुदायस्य आवश्यकत्वे तेनैव अर्थप्रतीतिसिद्धौ स्फोटः व्यर्थः इति चेन्न प्रत्येकवर्णाभिव्यक्तस्फोटस्य वाचकत्वेनैव उपपत्तौ वर्णसमुदायकल्पनस्य अनावश्यकत्वात् किञ्चित् वदति तव मतेपि वैयाकरणानां मतेपि त्वं किं वदसि वैयाकरणाः किं वदन्ति एकैकः वर्णः गकारात् एकः गकारात् गस्फोटः अभिव्यज्यते औकारात् औस्फोटः किञ्चित् वदामि भेदार्थं वदामि अथवा गकारात् एकः स्फोटः औकारात् अन्यः स्फोटः विसर्गात् अन्यः स्फोटः
परन्तु एवमपि न वक्तव्यम् इत्युक्ते एकस्य एव स्फोटस्य कश्चन अंशः तावत् इदानीम् एवं वदामः गोरूपपशुपदार्थस्य बोधनार्थम् एकः सम्पूर्णः कश्चन स्फोटः अपेक्षते तस्मिन् स्फोटे त्रयः अंशाः अङ्गीक्रियन्ते तत्र 1/3 अंशः गकारात् अभिव्यज्यते सेकेंड थर्ड अंशः तावत् औकारात् अभिव्यज्यते थर्ड पार्ट 1/3 पार्ट विद्यते किल तत् तावत् विसर्गात् अभिव्यज्यते इदानीं तावत् अस्माकं किम् इत्युक्ते अस्माकं पशुपदार्थ तस्मात् अभिव्यक्तात् स्फोटात् पशुपदार्थविषयकज्ञानं भवति एवं वैयाकरणाः वदन्ति तदेव सत्यं स्फुटतर स्फुटतम इति वदन्ति किल तत् सत्यं तद् तावत् प्रथमं यदि वदामि तर्हि क्लेशः इति कृत्वा तथा अहम् उक्तवान् एकः स्फोटः द्वितीयः स्फोटः वस्तुतः तथा नास्ति इदानीं सः वदति भवतु तवापि तव इत्युक्ते वैयाकरणानां मते अपि पशुरूपपदार्थबोधनाय सम्पूर्णः स्फोटः यः कश्चन अभिव्यक्तः भवति सः कदा पूर्णतया अभिव्यक्तः भवति इति पृष्टे गकार औकार विसर्गरूप समुदाय उच्चारणसमाप्त्यनन्तरमेव सोपि पूर्णः स्फोटः अभिव्यज्यते तवापि मते तर्हि तवापि समुदायस्य अपेक्षा विद्यते सः अयं वदति नैयायिकः तवापि समुदायापेक्षा विद्यते तर्हि गकार औकार विसर्गरूप समुदायात् यः स्फोटः अभिव्यज्यते तस्मात् स्फोटात् पशुपदार्थविषयकज्ञानम् इति कथनापेक्षया अत्र यः समुदायः त्वयापि अङ्गीकर्तव्यः स एव समुदायः वाचकः भवतु इति वैयाकरणं प्रति सः पृच्छति तदानीं सः वदति गकारेण स्फोटस्य एकः अंशः अभिव्यज्यते औकारेण द्वितीयः अंशः अभिव्यज्यते विसर्गेण तृतीयः अंशः अभिव्यज्यते इत्येव वयम् अङ्गीकुर्मः पुनः अपि समुदायः इति कश्चन समुदायेन एकः स्फोटः अभिव्यञ्जनीयः इति न वयम् अङ्गीकुर्मः समुदायः नापेक्षते एवञ्च समुदायः इति कश्चन नापेक्षते अस्माभिः एवञ्च एकस्य अर्थस्य बोधनाय यावान् स्फोटः अथवा यत् परिमाणविशिष्टः कश्चन स्फोटः अपेक्षते तत्स्फोट अभिव्यक्तिसमनन्तरं तत्पदार्थविषयकज्ञानं भवति एवञ्च एते वर्णाः संहत्य इत्युक्ते मिलित्वा एव स्फोटम् अभिव्यञ्जयेयुः इति न पृथक् पृथक् एकैकः वर्णः स्फोटम् अभिव्यञ्जयन्ति तावदेव एकमेव स्फोटम् तद् एवञ्च समुदायस्य अपेक्षा अस्माकं नास्त्येव इति वदति ननु तव मतेपि प्रत्येकवर्ण अभिव्यक्तस्फोटेन अर्थबोध अदर्शनात् सः वदति गकारात् एकः स्फोटः अभिव्यक्तः इदानीम् अर्थबोधः भवति वा न औकारात् एकः स्फोटः पृथक् स्वीकुरु औकारात् एकः स्फोटः अर्थबोधः भवति वा न केवल विसर्गात् न तर्हि तवापि समुदायः अपेक्षते किल इति एवं सः वदति तवापि गकार औकार विसर्गरूप समुदायः अपेक्षते स एव क्रमः अपेक्षते किल तर्हि समुदायः तत्र तावत् आनुपूर्वी एतत् सर्वं तवापि अपेक्षते अन्यथा नदी इत्यत्रवत् दकारव्यङ्ग्यः स्फोटः प्रथमम् ईकारव्यङ्ग्यः स्फोटः द्वितीयं नकारव्यङ्ग्यः स्फोटः तृतीयः अकार एवं रीत्या यदि भवति तर्हि नदी तत्र नदीरूपार्थबोधः न भवति किल एवञ्च तत्रापि तवापि मते अयमेव क्रमः अपेक्षते सर्वैः अपि वर्णैः एकः सम्पूर्णः स्फोटः अभिव्यञ्जनीयः सर्वं विद्यते किल अतः तवापि समुदाय अपेक्षा विद्यते किल इतिवत् पृच्छति परन्तु वैयाकरणः सत्यं परन्तु क्रमः मम अपेक्षते समुदायत्वेन तेषां मेलनस्य आवश्यकता नास्ति यथा वा मया उक्तं कोकोकोला विषये पृथक् पृथक् कश्चन आगत्य किञ्चित् क्षिपति मिलित्वा तद्वदेव अत्र
तवापि मते प्रत्येक वर्ण अभिव्यक्त स्फोटेन अर्थबोध अदर्शनात् वर्ण समुदायाभिव्यक्त स्फोटस्यैव वाचकता एवञ्च वैयाकरणानां तन्मतं नास्ति तथा मतम् इति स्वीकृत्य अयं वदति वर्ण समुदाय अभिव्यक्त स्फोटस्यैव वाचकता तवापि मते वाच्या इति कारणात् समुदायस्य आवश्यकत्वं तवापि विद्यते तर्हि तेनैव समुदायेनैव अर्थप्रतीतिसिद्धौ अर्थबोधः सिद्ध्यति इत्युक्ते स्फोटः व्यर्थः इति वदति इति चेन्न इति कः वदति वैयाकरणः प्रत्येक वर्णाभिव्यक्तस्फोटस्य वाचकत्वेनैव उपपत्तौ इदानीं प्रत्येक वर्ण अभिव्यक्तस्फोटस्य एव वाचकत्वम् उपपद्यते एवञ्च समुदायत्वेन अपेक्षा नास्ति इत्युक्ते किम् एकैकेनापि वर्णेन स्फोटः तावत् अभिव्यञ्जनीयः पुनः वर्णानां समुदायेन समुदायरूपः स्फोटः अभिव्यञ्जनीयः इति न वयम् अङ्गीकुर्मः एकैकशः एकः स्फोटः अभिव्यज्यते अन्तिम विसर्गेण स्मृतिस्थाने स्फोटः स्थाप्यते तावदेव स्मृतिविषये यथा वा एकस्मृत्यारूढत्वेन रूपेण तेषाम् एकपदत्वं तद्वत् स्फोटः तावत् व्यज्यते विसर्गेनापि स्फोटः व्यज्यते एवञ्च विसर्ग मिलित्वा पुनः समुदायेन स्फोटः अभिव्यञ्जनीयः इति न अवगतं वा प्रत्येकवर्णाभिव्यक्तस्फोटस्य प्रत्येकवर्ण इत्युक्ते गकारेण पृथक् स्फोटः औकारेण स्फोटः पृथक् इत्युक्ते एकः अंशः इत्यर्थः प्रत्येकवर्णाभिव्यक्तस्फोटस्य वाचकत्वेन उपपत्तौ प्रत्येकवर्णाभिव्यक्तः कः सम्पूर्णः स्फोटः सः किं वाचकः इत्युक्ते पुनः समुदायात् अभिव्यञ्जनीयः इति न निर्बन्धः वर्णसमुदायकल्पनस्य अनावश्यकत्वात् नास्ति अन्तिमवर्णातिरिक्तपूर्ववर्णेनाभिव्यक्तस्फोटादर्थबोधस्तु न रत्नपरीक्षणन्यायात् इदानीं तदा वर्ण अतिरिक्त इदानीं तावत् अन्तिमवर्णः अस्ति अन्तिमवर्णापेक्षया ये पूर्ववर्णाः सन्ति तैः पूर्ववर्णैः अपि कश्चन स्फोटः इत्युक्ते स्फोटस्य कश्चन अंशः तावत् अभिव्यक्तः तादृश अभिव्यक्तात् स्फोटांशात् अर्थबोधः भवतु इति पृष्टे तत् न भवति कथं रत्नपरीक्षणन्यायः इत्युक्ते एकं तावत् वज्ररत्नं विद्यते वज्रस्य तावत् 100 वारं घर्षणं कर्तव्यम् इति विद्यते तर्हि 1 2 3 इति 99 वारं क्रियते तत्र 100तमं तत्र 99 वारं तथा क्रियते अन्तिमं वारं विद्यते किल तत् यदि न क्रियते तदानीं तत्र वज्रमणेः तावत् घर्षणं समाप्तं न भवति तत्र शुद्धता न भवति एवञ्च अन्तिमवारापेक्षया पूर्व आवृत्तयः सन्ति किल तासाम् आवृत्तीनां यथा वा रत्ननिष्ठ साधुत्वनिरूपणं प्रति तेषां हेतुत्वं नास्ति तद्वदेव तत्र पूर्ववर्णैः अभिव्यक्तस्फोटांशानां तावत् अर्थबोधकत्वं नास्ति पूर्ववर्ण अभिव्यक्तस्फोटसहित अन्तिमवर्णाभिव्यक्तस्फोटस्यैव अर्थबोधकत्वम् इति अङ्गीकृतम् अवगतम् अन्तिमवर्णातिरिक्तपूर्ववर्णेनाभिव्यक्तात् स्फोटात् अर्थबोधस्तु न रत्नपरीक्षणन्यायात् यथा वज्रादिरत्नानां परिचयः बहुवारं चाक्षुषप्रत्यक्षे कृते जायते एवं पूर्ववर्णेनाभिव्यक्तस्फोटविषयकप्रत्ययेन आहितसंस्कारे चित्तदेशे अनन्तरं पश्यामः श्रीगुरुभ्यो नमः।